Welcome to Bhakti Mallika channel. Today we'll see Dwadashi Jyotirlinga Stotram. Shri Gurubhyo Namaha. Saurashtre Somanatham cha Srishaile Mallikarjunam Ujjainya Mahakalam cha ओंकारेश्वरममलेश्वरं परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करं सेतुबन्धे तु रामेशं नागेशं दारुकावने वारण्याशान्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेशं सुविशालके एतानि ज्योतिर्लिङ्गानि कायं प्रातः पठेन्नरः सप्तजन्म कृतं पापं स्मरणेन विनश्यति।